ओम श्री परमात्मने नमः। अस्मद्गुरुभ्यो नमः। अस्मत्परम गुरुभ्यो नमः। अस्मत्सर्वगुरुभ्यो नमः। श्री गुरुभ्यो नमः। हरिः ओम्। अस्मिन् वसुवसावो धारयन्त्विन्द्रः पूषा वरुणो मित्रो अग्निः इममादित्या उत विश्वे च देवान् ब्रह्मा वर्चसम् अस्य देवाः प्रदिशज्योतिरस्तु सूर्यो अग्निरुतवा हिरण्यम् सपत्ना अस्मदधारे भवन्तोत्तमन्ना कमदेरोहयेमम् येनेन्द्राय समभारः पयांशुत्तमेन ब्रह्माणा जातवेदाः तेन त्वमग्न इह वर्धयेमं सा जातानां श्रेष्ठय आदेयेनम् ऐषा यज्ञमुत वर्चो ददेहं रायस्पोषामुत चित्तान्यग्ने सपत्ना अस्मदधारो भवन्तोत्तमन्ना कमदेहरोहयेमम्। हरिः ओम्। स्वस्ति।